यादया देवी गंगे तनूजे निजे दीनके बालके शुद्ध भावोर्जिता सादयामय्यघोघापहे नित्यशो धीयतां माविलम्बोजनानां प्रिये देवी हे देहि मे सम्पदं शाश्वतीं देवताधीशिते पादपद्मद्वये देवदेवोत्तमे निश्चलां निर्मलां भावनां नीं यथा दुस्तरं सन्तरेत् को हि विद्वांसमाराध्यते देवी हे फल्गुरूपं फलं कामये नित्यशः नो हि राज्याधिपं प्राप्य दीनो जनो याचतेऽल्पं फलं काचतुलादिकं सेव्यते पूज्यते नम्यते धार्यते देवी गंगे पदद्वन्द्वमञ्जस्तराम्।